ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधा च गुरु च शुक्रः शनि राहु केतवः सर्वे ग्रहा शान्तिकरा भवन्तु। ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुध च गुरु च शुक्रः शनि राहु केतवः सर्वे ग्रहा शान्तिकरा भवन्तु। ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुध च गुरु च शुक्रः शनि राहु केतवः सर्वे ग्रहा शान्तिकरा भवन्तु।